जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचन्द्र परब्रह्मणे नमः। सर्गः 7, श्लोका नंबर 1। अथ सप्तमः सर्गः। सवेश्मजालं बलवान् ददर्श व्यासक्तवैदूर्यसुवर्णजालं यथा महत्प्रावृषिमेघजालं विद्युत्पिनद्धं सविहङ्गजालं। निवेशनानां विविधाश्च शालाः प्रधानशङ्खायुधचापशालाः मनोहराश्चापि पुनर्विशालाः ददर्श वेश्मादृशु चन्द्रशालाः। गृहाणि नानावसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्श स्वबलार्जितानि। तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्काधिपतेर्गृहाणि। ततो ददर्शोच्छ्रितमेघरूपं मनोहरं काञ्चनचारुरूपं रक्षोऽधिपस्यात्मबलानुरूपं गृहोत्तमं ह्यप्रतिरूपरूपम्। महीतले स्वर्गमिव प्रकीर्णं श्रिया ज्वलन्तं बहुरत्नकीर्णं नानातरूणां कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं नारीप्रवेकैरिव दीप्यमानं तडिद्भिरम्भोधरमर्च्यमानं हंसप्रवेकैरिव वाह्यमानं श्रियायुतं खे सुकृतं विमानम्। यथा नगाग्रं बहुधातुचित्रं यथा नभश्चग्रहचन्द्रचित्रं ददर्श युक्तीकृतचारुमेघचित्रं विमानं बहुरत्नचित्रम्। महीकृता पर्वतराजिपूर्णाः शैलाः कृता वृक्षवितानपूर्णाः वृक्षाः कृताः पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णम्। कृतानि वेश्मानि च पाण्डुराणि तथा सुपुष्पाण्यपि पुष्कराणि पुनश्च पद्मानि सकेसराणि वनानि चित्राणि सरोवराणि। पुष्पाह्वयं नाम विराजमानं रत्नप्रभाभिश्च विघूर्णमानं वेश्मोत्तमानामपि चोच्यमानं महाकपिस्तत्र महाविमानम्। कृताश्च वैदूर्यमया विहङ्गाः रूप्यप्रवालैश्च तथा विहङ्गाः चित्राश्च नानावसुभिर्भुजङ्गाः जात्यानुरूपास्तुरगाशुभाङ्गाः। प्रवालजाम्बूनदपुष्पपक्षाः सलीलमावर्जितजिह्मपक्षाः कामस्य साक्षादिव भान्ति पक्षाः कृता विहङ्गाः सुमुखाः सुपक्षाः। नियुज्यमानाश्च गजाः सुहस्ताः सकेसराश्चोत्पलपत्रहस्ताः बभूव देवी च कृता सुहस्ता लक्ष्मीस्तथा पद्मिनि पद्महस्ता। इतीव तद्गृहमभिगम्य शोभनं सविस्मयो नगमिव चारुकन्दरं पुनश्च तत्परमसुगन्धिसुन्दरं हिमात्ययेन गमिव चारुकन्दरम्। ततः सतां कपिरभिपत्य पूजितां चरन् पुरीं दशमुखबाहुपालितां अदृश्यतां जनकसुतां सुपूजितां सुदुःखितां पतिगुणवेगनिर्जितां। ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवर्त्मनः अपश्यतो भवदति दुःखितं मनः स चक्षुषः प्रविचरतो महात्मनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे सप्तमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।